नमः सर्वेभ्यः कक्षां प्रति सर्वेभ्यः स्वागतं व्याहरामि। A warm welcome to Learn to Chant Ashtadhyayi Chapter 3 course. We'll start with Mangalam. येनाक्षरसमां नाजमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौता गिरः पुंसां विमलैः शब्दवारिभिः समश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। अथ तृतीयोऽध्यायः। ध्यानस्तु वा? ब्राह्मणास्मि। क्रियादिभ्यश्ना तन्भुस्तुन्भुस्कन्भुस्कुन्भुस्कुञ्भ्यश्नुश्च स्तन्भुस्तुन्भुस्कन्भुस्कुन्भुस्कुञ्भ्यश्नुश्च स्तन्भुस्तुन्भुस्कन्भुस्कुन्भुस्कुञ्भ्यश्नुश्च हलश्नश्चानद्धौ हलश्नश्चानद्धौ छन्दसि शायजपि छन्दसि व्यत्ययो बहुलं लिङ्याशिष्यं लिङ्याशिष्यं कर्मवत् कर्मणा तुल्यक्रियः कर्मवत् तुल्यक्रियः तपस्तपः कर्म कस्यैव तपस्तपः कर्म कस्यैव न दुहस्नु न माञ्यक्षिणौ न दुहस्नु न मायच्छिणौ कुशिरजोः प्राचांस्यन् परस्मै पदं च कुशिरजोः प्राचांस्यन् परस्मै पदं च धातोः तत्रोपपदं सप्तमीस्थं कृदतिं वासरूपोस्त्रियां कृत्याः तव्यत्तव्यानीयरः अचोयत् पोरदुपधात् शकिसहोश्च गदमदचरयमश्चानुपसर्गे अवद्यपण्यवत्यागर्ह्यपणितव्यानिरोधेषु वह्यङ्करणम् अद्य स्वामि वैश्ययोः उपसर्ग्याकाल्या प्रजने अजर्यं संगतम् वदस्सु पिक्यप्च
भुवो भावे भुवो भावे भुवो भावे हनस्त च हनस्त च हनस्त च एतिस्तुषास्वृदृजुषः क्यप् एतिस्तुषा स्मृदृजुषः क्यप एतिस्तुषा क्यप ऋदुपधाच्चाक्लृपिचृतेः ऋदुपधाच्च क्लिपिचृतेः ऋदुपधाच्च क्लिपिचृतेः ईचखनः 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 भृजो संज्ञायाम् प्रियासंज्ञायां प्रियासंज्ञायां मृजेद्विभाषा मृजेर्विभाषा मृजेर्विभाषा राजसूयसूर्यमृषोद्यरुच्यकुप्यकृष्टपच्याप्यथ्याः राजसूयसूर्यमृषोद्यरुच्य कुप्यकृष्टपच्या व्यथ्याः राजसूयसूर्यमृषोद्यरुच्य कुप्यकृष्टपच्या व्यथ्याः भित्योद्ध्यौनदे भिद्योऽध्यौनदे भित्योऽध्यौनदे पुष्यसिद्ध्यौ नक्षत्रे पुष्यसिद्ध्यौ नक्षत्रे पुष्यसिद्ध्यौ नक्षत्रे विपूय विनीयजित्या मुञ्जकल्कहलिषु विपूय विनीयजित्या मुञ्जकल्कहलिषु विपूय विनीयजित्या मुञ्जकल्कहलिषु प्रत्यपिभ्याङ्ग्रहेश्छन्दसि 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 पदास्वैरिबाह्यावक्ष्येषु च पदास्वैरिबाह्यापक्ष्येषु च पदास्वैरिबाह्यापक्ष्येषु च विभाषाकृवृषोः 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 युग्यं च पत्रे युग्यं च पत्रे युग्यं च पत्रे अमावस्यदन्यतरस्याम् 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 छन्दसि निष्टर्क्य देवहूयोप्रणीयोन्नीयोच्छिष्यमत्यस्तर्याध्वर्यखन्यखान्य देवयज्ञा पृच्छ प्रतिशीप्य ब्रह्मवाद्यभाव्यस्ताप्योपचाद्य प्रीडानि छन्दसि निष्तर्क्य देवहूय प्रणीयोन्नीयोच्छिष्यमर्त्यस्तर्याध्वर्य खन्यखान्य देवयज्ञा प्रच्छ प्रतिशीव्य ब्रह्मवाद्य भाव्यस्ताव्योपचार्य प्रीडानि छन्दसि निष्तर्क्य देवहूय प्रणीयोन्नीयोच्छिष्यमर्यस्तर्याध्वर्य खन्यखान्यदेवयज्ञा पृच्छ प्रतिशीव्य ब्रह्मवाद्य भाव्यस्ताव्योपचार्य प्रीडानि ऋहलोऽन्यत् रहलोऽन्यत् रहलोऽन्यत् ओरावश्यके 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 आसुयुवपिरपिलपित्रपि च मश्च आसुयुवपिरपिलपित्रपि च मश्च आसुयुवपिरपिलपित्रपि च मश्च आनाद्यो नित्ये आनर्यो नित्ये आनर्यो नित्ये प्रणाद्यो सम्मतौ प्रणयो सम्मतौ प्रणयो सम्मतौ पाद्यसान्नाद्यनिकाद्यधाज्यामानहविर्निवाससामिधेनीषु पाय्यसान्नाय्यनिकाय्यधाय्यमानः विर्वाससामिधेनीषु पाय्यसान्नाय्यनिकाय्यधाय्यमानः विर्निवाससामिधेनीषु क्रतौ कुण्डपाद्यसञ्चाद्यौ क्रतौ कुण्डपाय्यसञ्चाय्यौ क्रतौ कुण्डपाय्यसञ्चाय्यौ अग्नौ परिचाद्योपचाद्यसमूह्याः
अग्नौ परिचाय्योपचाय्य समूह्याः अग्नौ परिचाय्योपचाय्य समूह्याः चित्याग्निचित्ये च चित्याग्निचित्ये च चित्याग्निचित्ये च ण्वुल्तृचौ न्वुल्तृचौ न्वुल्तृचौ नन्दिग्रहिपचादिभ्यो लुणिन्यचः नन्दिग्रहिपचादिभ्यो ल्युणिन्यचः नन्दिग्रहिपचादिभ्यो ल्युणिन्यचः ईगुपधज्ञाप्रीकिरः कः इगुपधज्ञाप्रीकिरः कः इगुपधज्ञाप्रीकिरः कः आतश्चोपसर्गे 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 पाघ्राध्माधेदृशः पाघ्रात्माधेर्तृशः पाघ्रात्माधेर्तृशः अनुपसर्गाल्लिम्पविन्दधारि पारिवेद्युदेजि अनुपसर्गाल्लिम्पविन्दधारि पारिवेद्युदेजि चेति साति साहिभ्यश्च अनुपसर्गाल्लिम्पविन्दधारि पारिवेद्युदेजि चेति साति साहिभ्यश्च अनुपसर्गाल्लिम्पविन्दधारि पारिवेद्युदेजि चेति साति साहिभ्यश्च ददाति दधात्योर्विभाषा ददाति दधात्योर्विभाषा ददाति दधात्योर्विभाषा ज्वलिति कसन्तेभ्योऽणः ज्वलिति कसन्तेभ्योऽणः ज्वलिति कसन्तेभ्योऽणः स्याद्व्यधाश्रुसंस्रवतीर्णवसा बहृलिह श्लिषश्वसश्च स्याद्व्यधाश्रुसंस्रवतीर्णवसा वह्निलिह श्लिषश्वसश्च स्याद्व्यधाश्रुसंस्रवतीर्णवसा वह्निलिह श्लिषश्वसश्च दुन्योरनुपसर्गे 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 विभाषाग्रहः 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 गेहे कः गेहे कः गेहे कः शिल्पिनिष्वन् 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 गस्थकन् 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 न्युट्च ञुच्च ञुच्च हश्च व्रीहिकालयोः हश्चव्रीहिकालयोः हश्चव्रीहिकालयोः पृसृल्वः समभिहारे बुन् पृसृल्वः समभिहारे वुन् पृसृल्वः समभिहारे वुन् आशिषि च आशिषि च आशिषिष आशिषि च प्रत्ययो मुण्डविदान्दीपजनक्रियादिभ्यो वद्ययुग्यं च स्याद्व्यधादश प्रत्ययो मुण्डविदान्दीपजनक्रियादिभ्यो वद्य युग्यं च स्याद्व्यधादश प्रत्ययो मुण्डविदान्दीपजनक्रियादिभ्यो वद्ययुग्यं च स्याद्व्यधादश इति पाणिनीयसूत्रपाठे तृतीयाध्याये तृतीयः पादः इति पाणिनीयसूत्रपाठे तृतीयाध्याये प्रथमः पादः इति पाणिनीयसूत्रपाठे तृतीयाध्याये प्रथमः पादः क्षम्यतां प्रथमः पादः We'll start with the second pada also today, since yesterday we had only the revision. अथ पाणिनीयसूत्रपाठे तृतीयाध्याये तृतीयः पादः अथ पाणिनीयसूत्रपाठे तृतीयाध्याये द्वितीयः पादः अथ पाणिनीयसूत्रपाठे तृतीयाध्याये द्वितीयः पादः
कर्मण्यन् कर्मण्यन कर्मण्यण वावामश्च ह्वावामश्च ह्वावामश्च आतोऽनुपसर्गेकः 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 सुपिस्थः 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 तुन्दशोकयोः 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 परिमृजापनुदोः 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 तुन्दशोकयोः परिमृजापनुदोः तुन्दशोकयोः परिमृजापनुदोः तुन्दशोकयोः परिमृजापनुदोः प्रेदाज्ञः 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 समिख्यः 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 गापोष्टक् गापोष्टक गापोष्टक हरतेः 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 अनुद्यमनेच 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 हरतेरनुद्यमनेच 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 वयसि च वयसि च वयसि च आङिताच्छील्ये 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 अर्हः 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 स्तम्भकन्नयोः स्तम्भकर्णयोः स्तम्भकर्णयोः रमिजपोः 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 स्तम्भकन्नयो रमिजपोः स्तम्भकर्णयो रमिजपोः स्तम्भकर्णयो रमिजपोः शमिधातोः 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 संज्ञायाम् संज्ञायां संज्ञायाम् अधिकरणे शेतेः अधिकरणे शेतेः अधिकरणे शेतेः चरेष्टः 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 भिक्षासेनादायेषु च भिक्षासेनादायेषु च भिक्षासेनादायेषु च पुरोग्रतोग्रेषु सत्तेः पुरोग्रतोग्रेषु सर्तेः पुरोग्रतोग्रेषु सर्तेः ऊर्ध्वे कर्तरि पूर्वे कर्तरि पूर्वे कर्तरि कृञो हेतु कृञो हेतु कृञो हेतु ताच्छील्यानुलोम्येषु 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 कृञो हेतु ताच्छील्यानुलोमेषु कृञो हेतु ताच्छील्यानुलोम्येषु कृञो हेतु ताच्छील्यानुलोम्येषु दिवा विभानिशा प्रभा दिवा विभा निशा प्रभा दिवा विभा निशा प्रभा भास्करान्तानन्तादि भास्कारान्तानन्तादि भास्कारान्तानन्तादि बहुनान्दी किं लिपि लिपिबलि बहुनान्दी किं लिपि लिबिबलि बहुनान्दी किं लिपि लिबिबलि बहुनान्दी किं लिपि लिपिबलि
बहुनान्दी किं लिपि लिबि बलि बहुनान्दी किं लिपि लिबि बलि भक्ति कर्तृचित्रक्षेत्र भक्तिकर्तृचित्रक्षेत्र भक्तिकर्तृचित्रक्षेत्र संख्याजङ्घा बाह्वहर यत् संख्याजङ्घा बाह्वहर्यत्तत् संख्याजङ्घा बाह्वहर्यत्तत् संख्याजङ्घा बाह्वहर्यत्तत् धनुररुषु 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 दिवा विभानिशा प्रभा भास्कारान्तानन्तादि दिवा विभा निशा प्रभा भास्कारान्तानन्तादि दिवा विभा निशा प्रभा भास्कारान्तानन्तादि बहुनान्दी किं लिपि लिबि बलि भक्ति कर्तृचित्रक्षेत्र संख्याजङ्घा बाह्वहर्यत्तत् धनुररुषु बहुनान्दी किं लिपि लिबि बलि भक्ति कर्तृचित्रक्षेत्र संख्याजङ्घा बाह्वहर्यत्तद्धनुररुषु बहुनान्दी किं लिपि लिबि बलि भक्ति कर्तृचित्रक्षेत्र संख्याजङ्घा बाह्वहर्यत्तद्धनुररुषु कर्मणि भृतौ कर्मणि भृतौ न शब्दश्लोककलह न शब्दश्लोककलह न शब्दश्लोककलह गाथा वीरचाटुसूत्रमन्त्रपदेषु गाथा वैरचाटुसूत्रमन्त्रपदेषु गाथा वैरचाटुसूत्रमन्त्रपदेषु स्तम्भशकृतोरिन् स्तम्भशकृतोरिन् हरतेर्धृतिनाथयोः पशौ हरतेर्धृतिनाथयोः पशौ हरतेर्धृतिनाथयोः पशौ फले ग्रहिरात्मम्भरिश्च फले ग्रहिरात्मम्भरिश्च फले ग्रहिरात्मम्भरिश्च छन्दसि वनसनरक्षिमथाम् छन्दसि वनसनरक्षिमथां छन्दसि वनसनरक्षिमथाम् ये जेःखश हे जेःखश हे जेःखश नासिकास्तनयोर्ध्माधेटोः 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 नाडीमुष्ट्योश्च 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 उदिकूले रुजिबहोः उदिकूले रुजिवहोः उदिकूले रुजिवहोः वहाभ्रेलिहः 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 परिमाणे पचः परिमाणे पचः परिमाणे पचः मितनखे च मितनखे च मितनखे च विध्वरुषोऽस्तुदः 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 असूर्यललाटयोः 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 दृशितपोः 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 उग्रं पश्येः उग्रं पश्येः उग्रं उग्रं हा सम्यक्
उग्रं पश्येः उग्रं पश्येः अम्मदपाणिन्धमाश्च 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 उग्रं पश्येरम्मदपाणिन्धमाश्च उग्रं पश्येरम्मदपाणिन्धमाश्च उग्रं पश्येरम्मदपाणिन्धमाश्च प्रियवशे वदः खच प्रियवशे वदः खच प्रियवशे वदः खच द्विषत्परयोस्तापेः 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 वाचियमोऽव्रते वाचियमो व्रते वाचियमो व्रते सर्पयोद्धारिसहोः पूः सर्वयोर्दारिसहोः पूः सर्वयोर्दारिसहोः सर्वकूलाभ्रकरीषेषु कषः सर्वकूलाभ्रकरीषेषु कषः सर्वकूलाभ्रकरीषेषु कषः मेघत्तिभयेषु कृञः मेघर्तिभयेषु कृञः मेघर्तिभयेषु कृञः कृञः क्षेमप्रियमद्रेञ्च क्षेमप्रियमद्रेण च क्षेमप्रियमद्रेण च आशिते भुवः करणभावयोः आशिते भुवः करणभावयोः आशिते भुवः करणभावयोः संज्ञायां भृतृवृजिधारिसहित संज्ञायां संज्ञायां भृतृ वृजिधारिसहितपिदमः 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 गमश्च ग्रमश्च ग्रमश्च गमश्च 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 क्षम्यताम् अन्तात्यन्ताध्व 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 दूरपारसर्वानन्तेषुडः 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 आशिषिहनः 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 अपेक्लेशतमसोः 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 कुमारशीर्षयोर्निनिः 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 लक्षणे जायापत्योष्टक लक्षणे जायापत्योष्टक लक्षणे जायापत्योष्टक अमनुष्यकर्तृके च अमनुष्यकर्तृके च अमनुष्यकर्तृके च शक्तौ हस्तिकपाटयोः शक्तौ हस्तिकपाटयोः शक्तौ हस्तिकपाटयोः पाणिघताडघौ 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 शिल्पिनि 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 आढ्यसुभगस्थूल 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 फलितनग्नान्धप्रियेषु पलितनग्नान्धप्रियेषु पलितनग्नान्धप्रियेषु च्व्यर्थेष्वच्वौ च्यर्थेष्वच्वौ च्यर्थेष्वच्वौ कृञः कृञः करणे क्षुन्
कृण्यः करणे ख्युन् कृण्यः करणे ख्युन् आढ्यसुभगस्थूलपलितनग्नान्धप्रियेषु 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 क्रियत्थेष्वच्वौ कृञः करणे ख्युन् च्यर्थेष्वच्वौ कृण्यः करणे ख्युन् च्यर्थेष्वच्वौ कृण्यः करणे ख्युन् कर्तरि भुवः कर्तरि भुवः हिष्णुच्कुखञौ खिष्णुच्छ्कुखञौ स्पृशोऽनुदके क्विन् स्पृशोनुदके क्विन् ऋत्विग्दधृक्स्रक् ऋत्विग्दधृक्स्रग् तत्र if you split it, it is srak srak digushnik दिगुष्णिक अंचुयुजिकृञ्चाञ्च अंचुयुजिकृञ्चाञ्च कृञ्चाञ्च कृञ्चाञ्च अंचुयुजिकृञ्चाञ्च ऋत्विक् वदतु अंचुयुजिकृञ्चाञ्च ऋत्विग्दधृक्स्रग् अंचुयुजिकृञ्चाञ्च दिगुष्णिक अंचुयुजिकृञ्चाञ्च ऋत्विग्दधृक्स्रग्दिगुष्णिक अंचुयुजिकृञ्चाञ्च मिलित्वा यदा वदामः तत्र ऋत्विग्दधृक्स्रग्दिगुष्णिगञ्चुयुजिकृञ्चाञ्च तत्र उष्णिगञ्चु इति वक्तव्यम् अस्तु अभ्यासार्थं त्यदादिषु दृशो नालोचने कञ्च त्यदादिषु दृशो नालोचने कञ्च त्यदादिषु दृशो नालोचने कञ्च सत्सु द्विषद्रुहदुहयुज सत्सु द्विषद्रुहदुहयुज सत्सु द्विषद्रुहदुहयुज युज युज विदभिदच्छिदजिनी विदभिदच्छिदजिनी राजामुपसर्गे पिक्विप् राजामुपसर्गे पिक्विप् तत्सु द्विषद्रुहदुहयुज विदभिदच्छिदजिनी राजामुपसर्गे पिक्विप् सत्सु द्विषद्रुहदुहयुज विदभिदच्छिदजिनी राजामुपसर्गे पिक्विप् सत्सु द्विषद्रुहदुहयुज विदभिदच्छिदजिनी राजामुपसर्गे पिक्विप् भजोन्विः भजोन्विः छन्दसि सहः छन्दसि सहः वहश्च कव्यपुरीशपुरीष्ये शून्युट् कव्यपुरीशपुरीष्ये शून्युट् कव्यपुरीशपुरीष्ये शून्युट् हव्येनन्तः पादम् हव्येनन्तः पादम् जनसनखनक्रमगमोविट् जनसनखनक्रमगमोविट् अदो नन्ने अदो नन्ने क्रव्ये च क्रव्ये च दुहः
कब्घश्च दुहः कब्घश्च दुहः कब्घश्च मन्त्रे श्वेतवहोक्थ मन्त्रे श्वेतवहोक्थ मन्त्रे श्वेतवहोक्थ एकक्षरं सम्यक् उक्तं मया सम्यक् उक्तं मन्त्रे श्वेत मन्त्रे श्वेत मन्त्रे श्वेत वहोक्थशस् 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 पुरोडाशः पुरोडाशोण्विन् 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 मन्त्रे श्वेतवहोक्थशस् पुरोडाशोण्विन् मन्त्रे श्वेतवहोक्थशस्पुरोडाशोण्विन् मन्त्रे श्वेतवहोक्थशस्पुरोडाशोण्विन् अवेयजः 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 विजुपेच्छन्दसि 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 आतोमनिन् क्वनिप् आतोमनिन् क्वनिप् आतोमनिन् क्वनिप् वनिपश्च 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 आतोमनिन् क्वनिप् वनिपश्च आतोमनिन् क्वनिप् वनिपश्च आतोमनिन् क्वनिप् वनिपश्च अन्येभ्योऽपि दृश्यन्ते अन्येभ्योऽपि दृश्यन्ते अन्येभ्योऽपि दृश्यन्ते विप्च विप्च क्विप्च कच स्थः कच स्थः कच सुप्यजातौ निनिस्ताच्छील्ये सुप्यजातौ निनिस्ताच्छील्ये सुप्यजातौ निनिस्ताच्छील्ये कर्तर्युपमाने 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 व्रते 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 बहुलमाभीक्ष्ण्ये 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 मनः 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 आत्ममाने खश्च आत्ममाने खश्च आत्ममाने खश्च भूते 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 करणे यजः करणे यजः करणे यजः कर्मणि हनः कर्मणि हनः कर्मणि हनः ब्रह्मभ्रूणवृत्रेषु क्विप् ब्रह्मभ्रूणवृत्रेषु क्विप् ब्रह्मभ्रूणवृत्रेषु क्विप् बहुलं छन्दसि बहुलं छन्दसि बहुलं छन्दसि सुकर्म पापमन्त्र सुकर्म पापमन्त्र सुकर्म पापमन्त्र पुण्येषु कृञः पुण्येषु कृञः पुण्येषु कृञः सोमे सुञः सोमे सुञः सोमे सुञः अग्नौ चेः अग्नौ चेः अग्नौ चेः कर्मण्य कर्मणि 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 अग्न्याख्यायाम् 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 कर्मण्यज्ञाख्यायाम् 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 कर्मणीनि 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 विक्रियः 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 कर्मणीनि विक्रियः कर्मणीनि विक्रियः कर्मणीनि विक्रियः दृशेः क्वनिप् दृशेः क्वनिप् दृशेः क्वनिप् राजनियुधिकृञः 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 सहेच
सहे च सप्तम्याञ्जनेर्डः सप्तम्यां जनेर्डः पञ्चम्यामजातौ पञ्चम्यामजातौ उपसर्गे च संज्ञायाम् उपसर्गे च संज्ञायाम् अनौकर्मणि अनौकर्मणि अन्येष्वपि दृश्यते अन्येष्वपि दृश्यते We'll stop with this. धन्यवाद Now we'll revise the previous pada. Those who would like to revise, kindly raise your hand. Ayan, Hello, Mahoday. Am I audible? namaskara. Namaskara, Hamza. Hari Om. Namaste. Namaste. Missed 20 of the. Hello. Hari Om. Hello. Am I audible? You're audible now. Hello. Okay. I have memorized till 21. Can I start? Okay. Okay. अथ पाणिनीयसूत्रपाठे तृतीयाध्याये प्रथमः पादः प्रत्ययः परश्च आद्युदात्तश्च अनुदात्तौ सुप्तितौ गुप्तिचिकित्सन् मान् वददांशान् भ्यो दीर्घश्चाव्यासस्य धातोः कर्मणः समानाकर्तृकादिच्छायां वा सुपात्मनः क्यच काम्यच्च उपमानादाचारे कर्तुक्यं सलोपश्च वृषादिभ्यो भुव्यच्चर्लोपश्च हलः लोहितादि लोहितादि लोहितादिडाज्भ्यः क्यश Thank you, Mahoday. लोहितादिभ्यां च कष्टाय क्रमणे कर्मणो रोमन्ततपोभ्यां वर्तिचरोः बाष्पोष्माभ्य बाष्पोष्मा बाष्पोष्मभ्यामुद्वमने क्षम्यतां बाष्पोष्मभ्यामुद्वमने शब्दवैरकलह भ्रकण्वा मेघेभ्यः करणे सुखादिभ्यः कर्तृवेदनायां नमो वरिवश्चित्र गाक्यच पुच्छभाण्डचीवराणिं उण्डमिश्रश्लक्ष्णलवणव्रतवस्त्रहलकलकृततुस्ते भ्रूणिच अस्तु सम्यक् उक्तम् इतोपि अभ्यासः करणीयः Mahoday, I had one doubt regarding sutra number 31. You told there is some correction regarding the position of dakara. Can you just repeat that? So here it is given as ardhadhatuke. It is not ardhadhatuke, it is ardhadhatuke. Okay. So there will be a dhakara and then again there will be a dhakara, right? Correct. So either you need to chant like this. This is ardhadhatuke. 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 Or you get like this. Ardhadhatuke. Can you please repeat the pronunciation for the second version? Ardhadhatuke. Ardhadhatuke. You stress here. Ardhadhatuke. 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 Ardhadhatuke.
Here it is just Ardha Dhatuke. Ardha Dhatuke. Okay. So Okay. both Thank you, of these are Mohoday. right. We chant the second version. In our class, we do that. It is called as Dvitva. So we do this chanting. This is completely wrong. What is given here is completely wrong. Okay. Okay. धन्यवाद महोदय. धन्यवाद. Okay, next a minute. भारती भी. महोदय नमस्कारः. नमस्कारः. कुतः महोदय? Whichever sutra you want to tell. Maybe 81 or 100. From 100 would be like to chant. महोदय क्षम्यतां जानकी अत्र 41 to 60 मया वक्तव्यम् अस्ति कण्ठस्थीकृतं just for पृच्छामि. गदमदचरयमश्चानुपसर्गे अवद्यपण्यवर्या गर्ह्यपणितव्या निरोधेषु वाह्यं करणम् अर्यस्वामि वैश्ययोः उपसर्या काल्या प्रजने अजर्यं सङ्गतं पदस्सुपिक्यप्च भुवो भावे हनस्तच एतिस्तु शास्वृद्रुजुषक्यप् ऋदुपधाच्छाक्लृपिच्छ्रुतेः ईचखनः मृङो संज्ञायां रुजेर्विभाषा राजसूयसूर्यमृषोद्य रुच्यपृष्ठपच्या व्यथ्याः भिद्योद्यौ नदे पुष्यसिद्ध्यौ नक्षत्रे विपूय विनीय जित्या मुञ्जकल्कहलिषु प्रत्यपिभ्यां ग्रहेश्छन्दसि पदास्वैरिबाह्यापक्षेषु च विभाषा कृवृषोः युग्यञ्च पत्रे अमावस्यदन्यतरस्यां छन्दसि निष्टर्क्य देवहूय प्रणीयोन्नियोच्छिष्यमर्यस्तर्याध्वर्य खन्यखान्य देवयज्या पृच्छ्य परतिशीव्य ब्रह्मवाद्य भाव्यस्ताव्योपचाय्य प्रोडानि धन्यवादः भगिनि. धन्यवादः. जानकी राजा भगिनी. विदां कुर्वन्त्वित्यन्यतरस्याम् अभ्युत्सादयां प्रजनयाञ्चिकयां रमयामतः पावयां क्रियाद्विदामक्रन्निति छन्दसि श्रीलुङ्गी श्लेषि च शलैकुबदादनिटः इक्सः श्लिषालिङ्गनेन दृशः नदृशः निश्रीदृसृभ्यः कर्तरी चङ्ग विभाषादेक्ष्योः गुपेश्छन्दसि नोनयति ध्वनयत्येलयति अर्दयतिभ्यः अस्यति व्यक्तिख्यातिभ्योऽङ्ग लिपिसि चिह्वश्च आत्मनेपदेष्वन्यतरस्यां पुषादिद्युतातिलृदितः परस्मै पदेषु सर्तिशास्त्यर्थिभ्यश्च इरितो वा जृस्तन्बु मृचु ग्लुञ्चुष्विभ्यश्च कृमृद्रुहिभ्यश्छन्दसि चिन्ते पदः दीपजनबुध पूरितायिप्यायिभ्योऽन्यतरस्याम्. अग्रे वदामि वा महोदय? अग्रेपि कण्ठस्थीकृतं वा? किञ्चित् एतादृशं भवति. ट्रै करोमि महोदय. अस्तु. अचः कर्मकर्तरि दुहश्च नरुधः तपोनुतापे च छिन्भावकर्मणोः सार्वधातुके यक् कर्तरि शप दिवादिभ्यश्यन् वा भ्राश भ्लाश भ्रमु क्रमु क्लमु त्रसि त्रुटिलशः यशोनुपसर्गात्
संयसश्च स्वादिभ्यश्नुः श्रुवश्रु च अक्षोण्यतरस्यां तनूकरणे तक्षः तुदादिभ्यशः रुधादिभ्यश्नं तनादिक्रीम्य उहु क्रयादिभ्यश्ना स्तन्बुस्तुन् क्रयादि तनादिक्रीम्य उहु धिन्वि कृन्व्योरच क्रयादिभ्यश्ना क्रिया क्रियादिभ्यश्ना स्तन्बुस्तुन् अस्तु महोदय धन्यवादः सुब्बलक्ष्मी भगिनी नमस्कारः आचार्य 82तः पठनीयं वा स्तम्भुस्तुम्भुस्कम्भुस्कुम्भुस्कुम्भ्यः श्नुश्च हलश्नः शानच्छौ छन्दसि शाय जपि व्यत्ययो बहुलं लिङ्ग्या शिष्यङ् कर्मवत् कर्मणा तुल्यक्रियः तपस्तपः कर्म कस्यैव न दुहस्नु नमां यक्षिणौ कृषिरजोः प्राचांक्ष्यन् परस्मैपदञ्च धातोः तत्रोपपदं सप्तमीस्थं कृदतिं वासरूपोस्त्रियां कृत्याः तव्यत्तव्यानीयरः अचोयत् पोरदुपधात् शकिसहोश्च गदमदचरयमश्चानुपसर्गे अवद्यपण्यवर्या गर्ह्यपणितव्या निरोधेषु वह्यङ्करणम् अर्यस्वामि वैश्ययोः उपसर्या काल्या प्रजनी धन्यवादः राघवेंद्र राव महोदय नमस्ते महोदय नमस्कार आर्यस्वामी वैश्ययोः उपसर्या काल्या प्रजने अजर्यं संगतं वदस्सुपि क्यप्च भुवो भावे हनस्तच एतिस्तुषा स्पृदृजुषः क्यप रुदुपधाच्च क्लिपि श्रुतेः ईचखनः भुञो संज्ञायां मृजेर्विभाषा राजसूय सूर्यमृषोद्यरुच्च कुप्य कृष्टपच्च व्यत्याह विद्योध्यौ नदे पुष्यसिद्ध्यौ नक्षत्रे विपूय विनीय जित्या मुञ्जकल्कहलिषु प्रत्यपिभ्यां ग्रहेश्छन्दसि पदास्वैरिबाह्यापक्षेषु च विभाषा कृवृषोः युग्यञ्च पत्रे अमावस्यदन्यतरस्यां छन्दसि धन्यवादः We'll end today's class with this. From next week onwards, we'll be doing the practice of second pada. So kindly practice the first pada at your home and come back for the next class. Just one point I wanted to highlight. When you ask everyone, the common mistake which we do is when we ask from where we have to start. So to ask that in Sanskrit, we tell kutrataha. That kutrataha is wrong. It should be kutaha or kasmat sutrat. Kutrataha is wrong because already you have told kutra. After that again you can't tell taha. So it should be either kutaha or it is kasmat. So just note that all of us do that mistake, but let us practice to tell the right form. अस्तु सर्वेभ्यः धन्यवादाः अग्रिमकक्षायाम् अग्रिमसप्ताहे मेलिष्यामः सर्वेभ्यः धन्यवादाः लोकाः समस्ताः सुखिनो भवन्तु येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः धन्यवादः महोदय नमस्कारः धन्यवादः महोदय